एक्लिप्स् मध्ये प्रोग्राम वैशिष्ट्यानां विषये विद्यमानेऽस्मिन् पाठे भवद्भ्यः स्वागतम्। पाठेऽस्मिन् वयम् एक्लिप्स् इत्यस्य सरलानि प्रोग्राम वैशिष्ट्यानि ज्ञास्यामः। अत्र वयम् उबुन्तु 11.10 जेडीके 1.6 अपि च एक्लिप्स् 3.7.0 इत्येतेषाम् उपयोगं कुर्मः। पाठमिमम् अनुसर्तुम् अस्माकं यन्त्रे एक्लिप्स् संस्थापितं भवेत्। अपि च भवन्तः एक्लिप्स् मध्ये सरलं जावा प्रोग्राम कथं लेखनीयं तत् कथं चालनीयमित्यपि जानीयुः। नो चेत् एतत् सम्बद्धपाठार्थं कृपया अधो विद्यमानं जालपत्रं पश्यन्तु। एक्लिप्स् IDE इत्यस्मिन् बहु सरलवैशिष्ट्यानि सन्ति। उदाहरणार्थम् ऑटो कम्प्लीशन, सिन्टैक्स हाइलाइटिंग, एरर् डायलॉग बॉक्स अपि च शॉर्टकट कीज। वयं प्रत्येकमपि वैशिष्ट्यं विस्तृतरूपेण पश्यामः। अहं फीचर्स् इति नाम्ना क्लास् रचितवान् अस्मि, अपि च मेन् मेथेड् अत्र योजितवान् अस्मि। वयं प्राथम्येन एक्लिप्स् मध्ये ऑटो कम्प्लीशन इति वैशिष्ट्यस्य विषये पश्यामः। मेन् मेथेड् इत्यस्य अन्तः ओपनिंग ब्रेस् टङ्कयित्वा enter नुदन्तु। पश्यन्तु, एतत् स्वयं तत्सम्बद्धं क्लोसिंग ब्रेस् अपि च कर्सर इत्यस्य स्थानं व्यवस्थापयति। एतत् यानि कोड्स् युगलेषु कार्यं कुर्वन्ति तानि पूर्णानि करोति। उदाहरणार्थं पेरांथिसिस्, ओपन पेरांथिसिस् टङ्कयन्तु। अत्र वयं पश्यामः यत् वयं केवलं ओपन पेरांथिसिस् टङ्कितवन्तः, अपि च एक्लिप्स् स्वयं क्लोसिंग पेरांथिसिस् योजयति। अत्र अवधेयं यत् यदि वयं द्वितीयवारमपि क्लोसिंग पेरांथिसिस् टङ्कयामः तदा एतद् वारद्वयं क्लोसिंग पेरांथिसिस् यथा न आगच्छेत् तथा अवदधाति। अहमधुना क्लोसिंग पेरांथिसिस् टङ्कयामि। अधुना पश्यन्तु, केवलं कर्सर वामतः गच्छति, अपरं पेरांथिसिस् न युज्यते। एवमेव डबल कोट् मध्ये अपि भवति। यदि ओपनिंग कोट् टङ्कयामः तर्हि तत् स्वयं क्लोसिंग कोट् टङ्कयति। यदि वयं क्लोसिंग कोट् अपि टङ्कयामः तर्हि तत् यथा द्वितीयं क्लोसिंग कोट् न आगच्छेत् तथा अवदधाति। अधुना अहं कोट् टङ्कयामि, तदा कर्सर वामपार्श्वं सरति, अपि च अपर कोट् न युज्यते। ऑटो कम्प्लीशन इति बहुमुखी वैशिष्ट्यं सत् एतत् कोड् इत्यस्य रचनानिर्वहणे महत् साहाय्यं करोति। अपि च पेरांथिसिस्, ब्रेस्, क्लोसिंग कोट् इत्येतेषाम् अदर्शनेन उद्भाव्याः दोषाः परिह्रियन्ते। अग्रिमवैशिष्ट्यं सजेशन इति। एतावत्पर्यन्तं टङ्कितं सर्वमपि मार्जयामः। वयं हेल्लो इत्येतत् प्रिंट् कर्तुं आउटपुट स्टेटमेंट लिखामः। सिस्टम् डॉट् पश्यन्तु, एक्लिप्स् इति ड्राप् डौन् सूचीं दर्शयति, यत्र च स्टेट्मेंट् इत्यस्य पूरणाय अपेक्षिताः ERR, IN, OUT, कन्सोल इत्यादयः सर्वाः सम्भावनाः सूचयति। अधः आउट इत्यत्र गत्वा enter नुदन्तु। पुनः डॉट इति टङ्कयन्तु। अधुना एक्लिप्स् आउट मॉड्यूल तः सलहां ददाति। अधः println इत्यत्र गत्वा enter नुदन्तु। अधुना पेरांथिसिस् इत्यस्य अन्तः कोट् इत्यनयोरन्तरे हेल्लो इति टङ्कयन्तु। अग्रिमं सिन्टैक्स हाइलाइटिंग इति वैशिष्ट्यम्। अत्र अवधीयताम्, पब्लिक क्लास पब्लिक स्टैटिक वॉइड इति द्वे कीवर्ड् विभिन्नवर्णे स्तः, अपि च हेल्लो इति नीलवर्णे अस्ति। एतेन एतत् स्ट्रिंग इति ज्ञायते। एतत् सिन्टैक्स हाइलाइटिंग इति वैशिष्ट्यं कीवर्ड् अपि च कोड् इत्येतेषां विविधान् भागान् पृथक् करोति। एक्लिप्स् इति प्रोग्रामर् कृते दोषान्वेषणे अपि साहाय्यं करोति। प्रोग्राम मध्ये दोषः वामभागे रेड् क्रास् चिह्नरूपेण सूचितः भवति। वयम् अस्मिन् प्रोग्राम मध्ये दोषः अस्ति इति द्रष्टुं शक्नुमः। दोषस्योपरि मौस् नयन्तु। तत्र वयं सेमिकोलोन् नष्टमस्ति इति दोषं पश्यामः। तस्य परिहारमपि वयं तत्र पश्यामः। वयमिति दोषम् अपरिहृत्य अग्रे सरामः।
यथा राइट क्लिक कृत्वा रन् एस् इति चित्वा तत्र एप्लिकेशन इति चिन्वन्तु। तर्हि वयं एरर् इति कांश्चन संवादपेटिकां पश्यामः यत्र च अत्र कश्चन दोषः अस्ति, अतः अग्रे गन्तव्यम् उत न इति पृच्छा भवति। अधुना वयम् अग्रे सरामः। वयमत्र दोषं दर्शयत् फलितं पश्यामः, अपि च वयं यदि प्रॉब्लम कंसोल प्रति गच्छामः तर्हि तत्र सर्वान् दोषान् तेषां परिहारान् च सूचिबद्धं पश्यामः। वयमधुना सेमिकोलन् योजनेन दोषं परिहरामः। रक्षितुं Ctrl S नुदन्तु। एक्लिप्स् मध्ये विद्यमानस्य प्रोग्राम कृते साहाय्यीभूतम् अपरं वैशिष्ट्यं नाम शॉर्टकट कीज। सर्वस्मिन् प्रोग्राम मध्ये विद्यमानं सामान्यं शॉर्टकट की इत्युक्ते रक्षितुं Ctrl S अपि च उद्घाटयितुं Ctrl O। एक्लिप्स् मध्ये अपि सामान्यतया उपयुज्यमानाभ्यः प्रक्रियाभ्यः शॉर्टकट की सन्ति। Ctrl F11 एतत् कोड् इत्येतत् रन् कर्तुमस्ति। इदं प्रयतामहे। Ctrl कीलं गृहीत्वा F11 कीलं नुदन्तु। पश्यन्तु अधुना कोड् इत्येतत् रन् भूत्वा फलिते हेल्लो इति प्रिंट् जातमस्ति। विभिन्नविकल्पेभ्यः विद्यमानः शॉर्टकट मेन्यू मध्ये दृश्यते। रन् इत्यत्र नुदन्तु। अत्र पश्यन्तु विकल्पानां वामभागे तेषां शॉर्टकट्स् सन्ति। अत्र डेबग कृते विद्यमानं शॉर्टकट इत्युक्ते F11। एषा बह्वी लघ्वी परं एक्लिप्स् मध्ये बहुधा उपयुज्यमाना प्रोग्रामिंग वैशिष्ट्यानां सूची वर्तते। वयम् इतोप्यधिकानि वैशिष्ट्यानि अग्रिमेषु पाठेषु ज्ञास्यामः। अत्र असौ पाठः समाप्यते। अस्मिन् पाठे वयम् एक्लिप्स् मध्यस्थानि प्रोग्रामिंग वैशिष्ट्यानि यथा ऑटो कम्प्लीशन, सिंटैक्स हाइलाइटिंग, एरर डायलॉग बॉक्स अपि च शॉर्टकट कीज इत्यादीनि कथम् उपयोक्तव्यानि इति ज्ञातवन्तः। पाठस्यास्य अभ्यासाय क्लास मध्ये हेल्लो इति प्रिंट् कर्तुं किञ्चन प्रोग्राम लिखन्तु। एतस्यां प्रक्रियायाम् एक्लिप्स् इत्यस्य सर्वाणि प्रोग्रामिंग वैशिष्ट्यानि उपयुज्यताम्। तेषां प्रक्रियाम् अवगच्छन्तु। स्पोकन ट्यूटोरियल प्रोजेक्ट विषये इतोप्यधिकं ज्ञातुम् अधः विद्यमाने लिंक मध्ये उपलभ्यं चलच्चित्रं पश्यन्तु। एतत् स्पोकन ट्यूटोरियल प्रोजेक्ट इत्यस्य सारांशं दर्शयति। यदि भवतां समीपे उत्तमं बैंडविड्थ नास्ति तर्हि एतद् अवचित्य पश्यन्तु। स्पोकन ट्यूटोरियल टीम पाठमिमम् उपयुज्य कार्यशालां चालयति। ये ऑनलाइन परीक्षायाम् उत्तीर्णतां यान्ति तेभ्यः प्रमाणपत्रमपि ददाति। अधिकविवरणार्थं contact@spoken-tutorial.org इति अणुसङ्केते सम्पृच्यताम्। स्पोकन ट्यूटोरियल प्रोजेक्ट टाल्क टू अ टीचर इति परियोजनायाः भागः अस्ति। इमं प्रकल्पं राष्ट्रिय साक्षरता मिशन इति संस्था ICT MHRD भारतसर्वकारः इत्यस्य माध्यमेन समर्थितवती अस्ति। अधिकविवरणार्थम् अधो विद्यमानं लिंक पश्यन्तु। अस्य पाठस्य अनुवादकः IIT बॉम्बेतः राकेशः, प्रवाचकश्च IIT बॉम्बेतः वासुदेवः। धन्यवादः।